चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां रत्नसानुशरासनं रजताद्रिशृङ्घनिकेतनं शिञ्जिनीकृतपन्नगेश्वर अच्युतानलसायकम् शिप्रदग्धपुरत्रयं त्रिदिवालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर चन्द्रशेखर चन्द्रशेखरक्ष मां शोभितं भाललोचनजातपावकदग्धमन्मथ विग्रहं भस्मदिग्धकलेभरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचन पूजिताङ्ग्रिसरोरुहं देवसिन्धुतरङ्गशीखरसिक्तशुभ्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर चन्द्रशेखर चन्द्रशेखरक्ष मां यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिक्षित चारुवामकलेबरं क्ष्वेलनीलगलं परश्वधदारिनं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर चन्द्रशेखर चन्द्रशेखरक्ष मां भेषजम्भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्गनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां भक्तवत्सलमर्चितं निधिमक्षयं हरितम्बरम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारुणभूहुतार्शन सोमपानिखिलात्कृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर चन्द्रशेखर विश्व मां विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूथ समन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पटेन्नहि तस्य मृत्युभयं भवेत् पूर्णमायुररोगतामखिलार्थसम्पदमादरं चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मां चन्द्रशेखर पाहि मां चन्द्रशेखर रक्ष मां चन्द्रशेखर पाहि मां मम चन्द्रशेखर रक्ष माम् इति श्रीचन्द्रशेखराष्टकं सम्पूर्णम्